सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। कदाचित् दोषित्वेन निर्दिश्य कश्चन जनः आनीतः अधिकारिभिः जनकस्य आस्थानं प्रति। दर्शनात् एव भासते स्म यत् सः दोषी न स्यात् इति। अतः राजा विचारणां प्रारब्धवान्। अधिकारिणः विवृतवन्तः तेन कः दोषः कृतः इति। राजा तं जनम् अपृच्छत्, भवता एतद्विषये किम् उच्यते इति। अधिकारिणां मिथ्यारोपात् खिन्नः सः जनः अवदत्, प्रभो, अहं किमपि न वदामि। भवान् यत् दण्डनं विद्यात् तत् सहर्षम् अङ्गीकरिष्यामि इति। राजा किं वा कर्तुं शक्नुयात्? दोषारोपस्य अनुगुणं सः दण्डनं श्रावितवान्। अनेन जनेन मदीयं राज्यं परित्यज्य गन्तव्यम् इति। एतत् श्रुत्वा सः जनः अवदत्, राजाज्ञा भवति सर्वदा शिरोधार्या। भवतः राज्यस्य सीमा कियत्पर्यन्तम् अस्ति इति यदि ज्ञायेत ततः ताम् अतिक्रम्य गमने मम आनुकूल्यं स्यात् इति। किम् अस्माकं महाराज्यस्य राजस्य सीमा न ज्ञायते त्वया? कश्चन मन्त्री सक्रोधम् अपृच्छत्। न ज्ञायते इत्यतः एव ननु पृच्छामि। मिथिलायाः सीमादिकम् अहं न जानामि, न तु महाराजस्य राज्यस्य इति अवदत् सः जनः। तत् श्रुत्वा राजा अचिन्तयत्, अनेन सत्यम् उच्यते। एतत् राज्यं पूर्वजेभ्यः मया प्राप्तम्। मदनन्तरजाः अपि एतत् राज्यं स्वीयमेव भावयन्ति। एवं स्थिते एतत् मम कथं भवेत्? अहमपि अस्य निर्वहणाकर्तृषु अन्यतमः। एतस्य स्वामित्वं नास्ति ममापि इति। अयं कश्चन महात्मा एव। अधिकारिभिः निर्दिष्टः दोषः अनेन न कृतः स्यात्, दोषारोपः मिथ्या एव स्यात् इति विचिन्त्य राजा मिथ्यारोपस्य मूलस्य अन्वेषणाय प्रयासम् अकरोत्। ततः तेन ज्ञातं यत् अनेन महानुभावेन कोऽपि दोषः न कृतः। द्वेषासूयादिकारणतः कैश्चित् दोषः आरोपितः इति। ततः राजा दोषिणं दण्डनम् आदिश्य तं महात्मानं क्षमां याचित्वा, मम स्वरूपं किम् इति स्मारितवते भवते अनेके धन्यवादाः इति कृतज्ञतापूर्वकम् उक्त्वा उपायनदानादिभिः तं संस्कृत्य सगौरवं प्रेषितवान्।